नियतिकृत नियम रहितां ह्लादैकमयीमनन्यपरतन्त्रां नवरसरुचिरां निर्मितिमादधति भारती कवेर्जयति। अद्य पर्यायोक्तालङ्कारस्य अवसरः वर्तते। पूर्वदिने काव्यलिङ्गालङ्कारः विचारितः। यत्र दृष्टं यत् कारक हेतु रूपेण वर्ण्यमानः वाक्यार्थः अनेक पदार्थः एक पदार्थः वा काव्यलिंगम वर्तते। अद्य पर्यायोक्तालङ्कारः विचारणीयः वर्तते। पर्यायोक्तालङ्कारस्य लक्षणं मम्मटेन एवं कृतम्। पर्यायोक्तं विना वाच्य वाचकत्वेन यद्वचः विवक्षितस्य अर्थस्य व्यंजनया प्रतिपादनम पर्यायोक्तम वर्तते। यह अर्थः वक्तुम् इष्टः भवति स साक्षात् अभिधया न उच्यते, अपितु व्यंजना व्यापारेण व्यंग्यत्वेन उच्यते। योऽर्थः वाच्यत्वेन विवक्षितः सन्नपि व्यंग्यत्वेन प्रतिपाद्यते, एतादृशी स्थितिः यत्र भवति तत्र पर्यायोक्तालङ्कारः। पर्याय शब्दः अत्र प्रकारान्तरस्य बोधकः। पर्यायेन प्रकारान्तरेण यह पदार्थः यद वस्तु उक्तं भवति। पर्यायेन प्रकारान्तरेण अत्र विवक्षितः अर्थः उक्तः भवति। पर्यायोक्तं विना वाच्य वाचकत्वेन यद्वचः। अस्य वृत्तौ लिखितम् अस्ति वाच्यवाचक भाव व्यतिरिक्तेन अवगमन व्यापारेण यत् प्रतिपादनम्। मम्मटः वदति यदत्र पर्याय शब्देन अवगमन व्यापारः ग्राह्यः, तो वाच्यवाचक भावः यः वर्तते, अभिधा व्यापारः यः वर्तते, तद भिन्नेन अवगमन व्यापारेण यत् प्रतिपादनम् तत्पर्यायेन प्रकारांतरेण भंग्यंतरेण
अन्यया भंग्या कथनात् पर्यायोक्तम् उच्यते। पर्यायोक्तस्य यल्लक्षणं मम्मटेन प्रोक्तं तत् अन्यत्र रसगंगाधरे परिष्कृतं वर्तते। विवक्षितस्य अर्थस्य भंग्यंतरेण प्रतिपादनं पर्यायोक्तम् अस्ति। पर्यायोक्तालंकार विषये एतत् स्वरूप विषये विविधानि मतानि सन्ति, किन्तु सर्वत्र कस्यचन विवक्षितस्य अर्थस्य प्रकारान्तरेण अभिहितत्वम् अभिधानम् अत्र भवति। तत्र उदाहरणं दीयते। यं प्रेक्ष्य चिररूढापि निवासप्रीतिरुज्झिता मदे नैरावनमुखे माने न हृदये हरेः। इदं पद्यं हयग्रीववध नामके महाकाव्ये आसीत्। यत् हयग्रीववधं कश्मीर कविना भर्तृमेण्ठेन प्रणीतम्। तत्र हयग्रीव नामकः यः असुरः यः ब्रह्मणः वरं प्राप्तवान् यत् अहं यदि मरिष्यामि तदा हयग्रीवस्यैव हस्तेन इति वरः तेन प्रार्थितः। तस्यैव वधाय भगवता विष्णुना हयग्रीवावतारः गृहीतः। तो हयग्रीव नामकः यः असुर विशेषः तस्य कीदृशः प्रभावः स प्रभावः अत्र वर्णितः वर्तते। हयग्रीवं यदा इंद्रः पश्यति तदा तस्मिन् इंद्रे मानः यः वर्तते स नष्टः भवति। हयग्रीवं दृष्ट्वैव स विचारयति यत् इदानीं मम सम्मानस्य कल्पना अपि कर्तुं न शक्यते, यतः अयं स्वर्गम् आक्रंस्यति। अहं पराजितः भविष्यामि इति केवलं दृष्ट्वा एव मानरहितः आत्मसम्मानरहितः इंद्रः भवति। किंच इंद्रस्य यः
ऐरावत नामकः गजः वर्तते, यस्य गजस्य गंडस्थलात् निरन्तरं मदजलं स्यन्दते, मदजलं निरन्तरं स्रवति प्रवहति, तत् मदजलं शुष्कं भवति यदा ऐरावतः हयग्रीवं पश्यति। पूर्वजाते हयग्रीवेन सह संग्रामे हयग्रीवस्य वज्रमुष्टि प्रहारेण व्यथितः यः ऐरावतः जातः, स ऐरावतः तां व्यथां झटिति स्मरति, पुनः भयेन तस्य मदजलं शुष्कं भवति। तो यम ऐरावतं दृष्ट्वा इंद्रः, यम हयग्रीवं दृष्ट्वा इंद्रः ऐरावतश्च मदमान मुक्तो भवतः, मदेन मुक्तः ऐरावतः भवति, मानेन मुक्तः शक्रः इंद्रः भवति। अत्र कविना विवक्षितः अर्थः वर्तते ऐरावन शक्रौ मदमान मुक्तौ जातौ। ऐरावतः मदेन मुक्तः जातः, शक्रेण मुक्तः जातश्च। हयग्रीवं दृष्ट्वा ऐरावत शक्रौ मदमान मुक्तौ अभवताम् इति विवक्षितः अर्थः। सोऽर्थः अत्र व्यङ्ग्यत्वेन प्रतिपाद्यते। तत्र स एव अर्थः प्रकारान्तरेण अत्र उक्तः। यं प्रेक्ष्य यं विलोक्य चिररूढापि चिरं यावत् प्रगाढापि या वर्तते निवास प्रीतिः, निवासस्य प्रेम सा निवास प्रीतिः उज्झिता त्यक्ता। केन तर्हि उच्यते ऐरावण मुखे। ऐरावणः नाम ऐरावतः गजः। ऐरावतस्य गजस्य मुखे मदेन मदजलेन चिररूढ़ा अपि निवास प्रीतिः उज्झिता त्यक्ता। एवं हरेः एवं मानेन
सम्मानेन हरेः इंद्रस्य हृदये या चिररूढ़ा निवास प्रीति सा त्यक्ता। ऐरावणस्य मुखे मदस्य निवासे प्रगाढ़ा प्रीति आसीत्। एवं इंद्रस्य हृदये सम्मानस्य निवासे महती प्रीति आसीत्, किंतु सा चिररूढ़ा प्रगाढ़ा निवास प्रीति त्यक्ता। मदेन यम हयग्रीवं प्रेक्ष्य ऐरावण मुखे चिररूढ़ापि निवास प्रीति त्यक्ता। एवं मानेन यम प्रेक्ष्य चिररूढ़ापि निवास प्रीति त्यक्ता। अत्र प्रेक्ष्य इति त्वान्तेन बोध्याया वर्तते प्रेक्षण क्रिया। अस्याः क्रियायाः कर्तृत्वं मदे वर्तते। एवं तत्कर्तृत्वं माने वर्तते। मदः एव हयग्रीवं पश्यति, मानः एव हयग्रीवं पश्यति। ततः चिररूढ़ां मुखनिष्ठां निवास प्रीतिम इंद्र हृदयनिष्ठां निवास प्रीतिम च त्यजति। एवं अत्र उज्झिता इति पदेन बोध्याया वर्तते त्यागक्रिया एवं प्रेक्षण क्रिया। तो उभयोः समान कर्तृकत्वं वर्तते। मदः एव हयग्रीवं पश्यति, मदः एव निवास प्रीतिं त्यजति। एवं मानः एव हयग्रीवं पश्यति, मानः एव निवास प्रीतिं त्यजति। अत्र वस्तुतः वर्तते ऐरावतः यदा हयग्रीवं पश्यति तदा तस्य मदः शुष्यति। एवं इंद्रः यदा पश्यति हयग्रीवं तदा तस्य मानः अपगतः भवति। एवं अत्र प्रेक्षण क्रियायाः कर्तृत्वं यत् ऐरावते वर्तते, यत् इंद्रे वर्तते, तत्कर्तृत्वं अत्र मदे माने च आरोपितम् अस्ति। अत्र हरेः हृदय पदार्थे विशेषणता
वर्तते एवं ऐरावणस्य मुखपदार्थे विशिष्य वर्तते मदमानयोः एव कर्तृत्वम् अत्र अस्ति। तर्हि अर्थः भवति यद्धयग्रीवकर्मक प्रेक्षणोत्तरकालिकी मदमान कर्त्रिका चिररूढ़ निवास प्रीति कर्मिका एवं मुख हृदयाधिकरणिका या वर्तते त्याग क्रिया इति पार्ष्ठिकः मानसः बोधः भवति। उज्झन क्रियायाः कर्मता निवास प्रीतो वर्तते। अयम श्लोकः यदा पठ्यते कि मदः ऐरावतस्य मुखे निवास प्रीतिं त्यक्तवान् एवं मानः इंद्रस्य हृदये निवास प्रीतिं त्यक्तवान् इति यदा वाच्यार्थः ज्ञायते तदा अनेन व्यङ्ग्यार्थः निष्पन्नः भवति यत् कविः विवक्षति हयग्रीव दर्शनानन्तरम् ऐरावण शक्रौ मदमान मुक्तौ। तो मदमान मुक्तौ ऐरावण शक्रौ स्तः जातौ इति व्यङ्ग्यं वर्तते। अयं व्यङ्ग्यार्थः अस्ति। स व्यङ्ग्यार्थः ऐरावण शक्रौ मदमान मुक्तौ जातौ इति व्यङ्ग्यम् अपि अत्र शब्देन उच्यते, अर्थात शब्द व्यापारेण प्रतिपाद्यते। अतः यदि पश्यामः तदा वाच्यस्य विषयाः ये पदार्थाः सन्ति तो वाच्य प्रतीतेः विषयाः के सन्ति? स एव हयग्रीवः, सा एव निवास प्रीतिः, तस्य उज्झनं स एव मदः, स एव ऐरावतः, स एव इंद्रः, स मानश्च। ऐरावण शक्रौ मदमान मुक्तौ जातौ इति व्यङ्ग्य शरीरं वर्तते। तो व्यङ्ग्यतायाः व्यङ्ग्य ज्ञानस्य विषयाः एते एव पदार्थाः सन्ति। चत्वारः ऐरावतः, शक्रः, मदः, मानः एवं मुक्तो इति कथनेन मोचन क्रिया, त्याग क्रिया एवं व्यङ्ग्य शरीरम् आदाय वक्तुं शक्यते यत् अत्र मुख्य रूपेण पंच पदार्थाः ऐरावतः, इंद्रः, मदः, मानः तयोः मोकः त्यागः इति मुख्य रूपेण वाच्यस्य विषयाः सन्ति।
व्यंग्यस्य विषयाः सन्ति ते एव विषयाः तत्र यं प्रेक्ष्य चिररूढापि इति तेऽपि विषयाः चिररूढः निवास प्रीति इत्यादि शब्देन उक्ताः। अतः वक्तुं शक्यते यत् तेन तस्मात् कारणात् यदेव उच्यते यदेव वस्तु तत्र उच्यते तदेव व्यंग्यम् अस्ति। तर्हि अत्र पूर्वं विरोधः प्रतीयते कि व्यंग्यः पदार्थः अन्यः भवति, वाच्यः अन्यः भवति, व्यंग्य विषयः अन्यः, वाच्य विषयः अन्यः भवति। अत्र यदेव व्यंग्यं तदेव उच्यते तदेव शब्देन अभिधा व्यापारेण प्रतिपाद्यते। एवं एकस्मिन्नेव वस्तुनि वाच्यतायाः व्यंग्यतायाश्च विरोधः भवति। एकस्मिन्नेव पदार्थे वाच्यता व्यंग्यता च न संभवति। तो यदेव उच्यते तदेव व्यंग्यम् इति कथने विसंगतिः प्रतीयते। वाच्यता व्यंग्यतयोः भिन्नाधिकरणत्वात् अतः अग्रे उच्यते आम व्यंग्यः स एवार्थः वाच्यः अपि स एवार्थः किंतु तत्र प्रकारः भिन्नः वर्तते। यथा व्यंग्यं वर्तते यथा अर्थात येन प्रकारेण व्यंग्यं वर्तते तथा न उच्यते अर्थात अभिधया प्रतिपाद्यते। व्यंग्ये अर्थात व्यंग्य दशायां वाच्य दशायां च प्रकारता भिन्ना भवति, विशेषणता भिन्ना भवति। व्यंग्यतावच्छेदकम् अन्यत् भवति, वाच्यतावच्छेदकम् अन्यत् भवति। व्यंग्यवाच्यरूपयोः धर्मिणोः एकत्वेपि तद्गतः यः वर्तते धर्मः स भिन्न भिन्नः भवति। अतएव उच्यते यथा तु व्यंग्यं तथा न उच्यते। येन प्रकारेण व्यंग्यं वर्तते तेन प्रकारेण तद् व्यंग्यं न अभिधया प्रतिपाद्यते, न प्रतिपादितः अत्र। अत्र सूक्ष्म रूपेण यदि वयं पश्यामः तर्हि ऐरावन शक्रौ तो ऐरावते शक्रे इंद्रे च विशेष्यता अस्ति। तत्र मदमानमोकः मदमानयोः जः त्यागः वर्तते सप्रकारतया प्रतीयते, विशेषणतया प्रतीयते। तो मदमान मुक्तौ ऐरावन शक्रौ अत्र मदः मानश्च मोचन क्रियायां विशेषणम्। मोचन क्रिया तु
तप्रत्यय बोध्ये कर्मणि विशेषणीभूता कर्मजत वर्तते तत् अभेद संबंधेन ऐरावण शक्र पदार्थे विशेषणम भवति। तो मदमान मोक कर्मा भिन्नौ ऐरावण शक्रौ। अत्र ऐरावतस्य शक्रस्य च इंद्रस्य च मुख्य विशेष्यता वर्तते। विशेष्य रूपेण ऐरावण शक्रो यत्र वर्णितौ, किंतु वाच्य दशायां यदा पश्यामः तदा तत्र हरिपदवाच्यः यः शक्रः वर्तते स तद्वाक्यार्थे विशेषणीभूतः। पार्ष्ठिकान्वये हरिशब्दस्य प्रकारता हृदये प्रतीयते। एवं ऐरावत पदार्थस्य प्रकारता मुखे प्रतीयते। और मदः यः वर्तते सोत्र कर्तृत्वेन विवक्षितः वर्तते, किंतु व्यंग्य शरीरे मदमानौ यो वस्तः तौ मोचन क्रिया द्वारा ऐरावण शक्रयोः विशेषणत्वेन विवक्षितो स्तः। एवं प्रकार भेदः यत्र वर्तते तत्र भंग्यंतरं वर्तते प्रतिपादनस्य। ऐरावणे एवं च हरिपदवाच्ये शक्रे इंद्रे श्लोके प्रकारता अस्ति। अत्र तु ऐरावण शक्रयोः व्यंग्य शरीरे विशेष्यता वर्तते। मदमानयोश्च प्रकारता वर्तते। वाच्येपि मद मानयोः यद्यपि उज्झन क्रियायां कर्तृत्वेन प्रकारत्वम् अस्ति, किंतु वाच्य दशायां मदे माने च कर्तृत्व धर्मः वर्तते। कर्तृत्वं प्रकारेण प्रतीयते, किंतु व्यंग्य दशायां अत्र मोचन क्रियां प्रति मदमानयोः कर्तृत्वेपि मुक्ति द्वारा ऐरावण शक्रयोः विशेषणता प्रतीयते। एवं विशेष्य विशेषण भावः अत्र भिन्नः अस्ति। अतएव पर्यायेन प्रकारान्तरेण अत्र व्यंग्यस्य वचनं वर्तते। व्यंग्यस्य यभिधया यत् प्रतिपादनं वर्तते व्यंग्यार्थस्य तत् प्रकारान्तरेण अस्ति। अतएव उक्तं
यथा तु व्यंग्यम न तथोच्यते प्रकार भेदेन प्रकारांतरेण एकस्यैव अर्थस्य वाच्यता व्यंग्यता च संभवति। अत्र उदाहरणं दीयते यत् ज्ञानं द्विविधं भवति। प्रत्यक्ष ज्ञानम् एकं भवति निर्विकल्पकं ज्ञानम्। तो निर्विकल्पकं ज्ञानं निष्प्रकारकं भवति। तस्मिन् ज्ञाने यह पदार्थः प्रतीयते तयोः पदार्थयोः विशेष्य विशेषण भावः अर्थात संसर्गः न विषयी भवति। यत् किंचित एतत् इत्येव भाति। यथा यदि कश्चन शुक्लः गौः चलति तर्हि चलति शुक्ले गवि यदा दर्शनं भवति चक्षुषा प्रत्यक्षं भवति। तत्र प्रत्यक्षस्य विषयः विषयः यः वर्तते स गोत्वं भवति। गो व्यक्तिः भवति, शुक्ल गुणः भवति, चलन क्रिया भवति। अत्र गो पदार्थादीनां परस्परः संसर्गः न प्रतीयते। शब्दस्यापि तत्र संसर्गः न भवति। तो नाम जात्यादि योजना रहितम् एतत् ज्ञानं भवति। यत्र नाम्नः शब्दस्य संबंधः प्रतीयते अथवा जातेः संबंधः समवायादि प्रतीयते। संबंधः यस्य ज्ञानस्य विषयः भवति स ज्ञानः तद् ज्ञानं सविकल्पकम उच्यते। तो निर्विकल्पक ज्ञानस्य विषयाः ये गवादयः पदार्थाः भवन्ति ते एव गवादयः पदार्थाः पश्चात् सविकल्पक ज्ञानस्यापि विषयाः भवन्ति। पूर्वं कस्यचन पदार्थस्य यत् प्रथमं प्रत्यक्षं भवति तत्र प्रतीयते यत् किंचित् एतत् वर्तते। तत्र प्रत्यक्ष विषयाः गवादयः एव पदार्थाः भवन्ति, किन्तु तत्र गोत्व शुक्लगुण चलनादि क्रियाणां संबंधः न भासते। अभिन्नत्वेन गोत्वस्य गो व्यक्तेश्च शुक्लगुणस्य शुक्लव्यक्तेश्च चलनक्रियायाः चलनक्रियाश्रयस्य च व्यक्तेः अभेदः एव प्रतीयते। भेदः निर्विकल्पक ज्ञानस्य विषयः न भवति। तो निर्विकल्पक ज्ञानस्य यह विषयः स एव पश्चात् सविकल्पक ज्ञानस्य विषयः भवति। तो एकः एव पदार्थः
सविकल्पक ज्ञानस्य विषयः यथा भवति निर्विकल्पक ज्ञानस्य च विषयः भवति। तथैव एकः अपि पदार्थः वाच्यः अपि प्रकारभेदेन भवितुम् अर्हति, व्यङ्ग्यः अपि प्रकारभेदेन भवितुम् अर्हति। यथैकस्मिन् पदार्थे गोत्व गोशुक्लादौ निर्विकल्पक ज्ञान विषयता सविकल्पक ज्ञान विषयता च विरुद्धा न भवति। तत्र सविकल्पक ज्ञाने संसर्गः प्रतीयते, गोत्व गो व्यक्तेः शुक्ल गुण व्यक्तेः समवायादि संसर्गः अपि प्रतीयते। गोत्वे प्रकारता भवति, गोत्वं समवायेन गोव्यक्तौ प्रकारतया भाति, शुक्लगुणः चलनक्रियायपि समवायेन गोव्यक्तौ प्रकारतया भाति। सविकल्पक ज्ञाने एवं गोव्यक्तिः गोद्रव्यम यत् वर्तते तत् विशेष्यतया भाति। एवं विशेष्य विशेषण भाव रूपेण सविकल्पक ज्ञानस्य विषयः स एव पदार्थः भवति। तदेव अग्रे उच्यते यथा गवी शुक्ले चलति दृष्टे सति, चलति शुक्ले गवी दृष्टे सति, चक्षुः सन्निकृष्टे सति, चक्षुषा संबद्धे सति, गौः शुक्लः चलति इति विकल्पः भवति। कल्परहितः निर्विकल्पः निर्विकल्पात्मकं ज्ञानं भवति। पुनः अग्रे यदेव दृष्टं यदेव गोत्वादि वस्तु दृष्टं तदेव विकल्पयति। सविकल्पक ज्ञानस्य विषयं करोति, तत्र भेदं करोति। इदं विशेषणम् इदं च विशेषणम् विशेष्यम् इति। तो यद्यपि सविकल्पक निर्विकल्पक ज्ञानयोः विषयाः ते एव पदार्था भवन्ति। ये निर्विकल्पक ज्ञान विषयाः पदार्थाः ते एव सविकल्पक ज्ञान विषयाः भवन्ति। किन्तु प्रकारः भिद्यते, अतः कथयति न तु यथा दृष्टं तथा विकल्पयति। यथा पूर्वं दृष्टं तथैव न विकल्पयति, सविकल्पक ज्ञान विषयी करोति, न सविकल्पक ज्ञान विषयी करोति। कथम तर्हि उच्यते यतः अभिन्ना संसृष्टत्वेन दृष्टम्। अभिन्नत्वेन गोत्व गोद्रव्यादयः गोत्व गोद्रव्यादि वस्तु अभिन्नत्वेन दृष्टं प्रत्यक्ष विषयी कृतम्। पुनः असंसृष्टत्वेन दृष्टम्। संसृष्टत्वं नाम संबन्धः। गोत्वं केन पदार्थेन संसृष्टं वर्तते, तत्र संसृष्टत्वस्य
विशेषणे संबंधस्य भानं तत्र न भवति। तेवं अभिन्नत्वेन असंसृष्टत्वेन च दृष्टं वर्तते यत् वस्तु तदेव भेद संसर्गाभ्याम विकल्पयति कि गोत्वं वर्तते जाति ही गो अस्ति व्यक्ति द्रव्यम उभयोः समवायः संसर्गः एवं भेदेन संसृष्टत्वेन च तान एव पदार्थान सविकल्पक ज्ञान विषयी करोति कश्चित् करोति। एवं मम्मटेन प्रोक्तम यत् विवक्षितः यः अर्थः वर्तते सोऽर्थः एव प्रकारान्तरेण पर्यायेन अभिधीयते। विवक्षितस्य अर्थस्य प्रकारान्तरेण व्यञ्जनाव्यापारेण प्रतिपादनम् अस्ति। पर्यायोक्तम् अलंकारः एवं अत्र ऐरावण शक्र रूपयोः पदार्थयोः एकत्वेपि प्रकार भेदात् वाच्यता व्यंग्यता च संभवति। अत्र या पंक्तिः वर्तते ऐरावण शक्रौ मदमान मुक्तौ जातौ, अत्र रसगंगाधरकारेण उक्तम् किम ऐरावण शक्रौ मदमान मुक्तौ जातौ इति व्यंग्यम इति पंक्ति अस्ति। तत्र रसगंगाधरे प्रतिपाद्यते व्यंग्यता वस्तुतः मदमानयोः मोके वर्तते। मदमान त्यागे एव मदमान त्याग रूपः यः धर्मः वर्तते सद्धर्मः एव अत्र व्यंग्यः वर्तते। धर्मी यः वर्तते धर्मिणौ यौ ऐरावण शक्रौ तौ तु यं प्रेक्ष्य चिररूढ़ापि इति पद्ये हरिपदेन रावणपदेन च वाच्यौ एव स्तः। अतः एषा या काव्य प्रकाशस्य पंक्तिः वर्तते ऐरावण शक्रौ मदमान मुक्तौ जातौ इति व्यंग्यम, तो इति समग्रम व्यंग्यम नास्ति अपितु मदमान त्यागः यः वर्तते धर्मः स धर्मः एव व्यंग्यः अस्ति। ऐरावण शक्र रूपौ यौ धर्मिणौ तौ तु अत्र वाच्यौ जातौ। तो अत्र मदमान त्याग रूपस्यैव धर्मस्य यः मदमान त्यागस्य आश्रयभूतौ धर्मिणौ यौ ऐरावण शक्रौ अर्थात मदत्यागस्य आश्रयः ऐरावतः मानत्यागस्य आश्रयः वर्तते शक्रः। एतौ उभौ वाच्यौ अत्र स्तः, किंतु धर्मस्य व्यंग्यता वर्तते। किंतु यथा श्रुतम् एव एतत् ग्रंथम् अन्ये योजयन्ति। तत्र रसगंगाधरस्य
मर्म प्रकाश टीकाकारः यः महावैयाकरणः नागेश भट्टः स कथयति यत् यौ ऐरावन शक्रौ वाच्यो वस्तः तौ ऐरावन शक्रौ भिन्नौ यतो हि तत्र प्रकारत्वं वर्तते किंतु जो व्यंग्यौ ऐरावन शक्रौ तौ तु विशेष्य भूतौ वस्तः एवं प्रकारत्वस्य विशेष्यत्वस्य च भेदात् एकस्मिन्नपि ऐरावने अथवा शक्रे भेदः कल्पनीयः यथा एकः एव आकाशः घटमठादिना उपाधिना भिन्नः भवति तथैव अत्र प्रकारभेदात् एतौ भिन्नौ स्तः उक्तं वर्तते औपाधिक भेदेन घटाकाशादिषु भेद प्रतीतिवत् धर्म रूपोपाधि भेदेन धर्मिनोपि भेदात् व्यंग्यस्य अभिधा विषयत्वं व्यंग्यस्य भेदात् अस्तु अत्र बहुधा गहनः विचारः प्रचलति पर्यायोक्तालंकारस्य स्वरूपम् अपि भिन्न भिन्न रूपेण प्रतिपादितम् अलंकार सर्वस्वकारः कथयति गम्यस्यापि व्यंग्यस्यापि भंग्यंतरेण प्रतिपादनम् अभिधानम् पर्यायोक्तम् तो यह व्यंग्यः पदार्थः वर्तते स पदार्थः तस्य प्रकारांतरेण अर्थात कारणत्वादिना अभिधानम् यदि व्यंग्यः पदार्थः कार्यभूतः विवक्षितः कार्यभूतः अर्थः विवक्षितः तर्हि तस्य कारणात्मना अभिधानम् कारणद्वारा कार्यस्य प्रतिपादनम् कार्यद्वारा कारणस्य प्रतिपादनम् इत्यादि अस्ति एवं यदि कश्चित् वदति विष्णवे नमः अत्र विष्णुत्वं विष्णौ प्रकार रूपेण भाति किंतु यदि केनचित् उच्यते येन राहु शिरश्छिन्नं तस्मै नमः अत्र विष्णौ राहुच्छेद कर्तृत्वं प्रकारतया भासते एवं प्रकार भेदः तत्र भवति पुनः अभिनव गुप्तकाराः पादाः वदन्ति पर्यायेन अर्थात वाच्यात् अतिरिक्त प्रकारेण व्यंग्यम उपलक्षितुम् अभिहितं पर्यायोक्तम् किंतु सार रूपेण काव्य प्रकाश कृता यदुक्तं तदेव सम्यक आभाति एवं
पर्यायोक्तालंकारः अद्य यथा बुद्धि विचारितः एतत् प्रसंगस्थः ग्रन्थः सुकुमारमतीनां कृते गभीरः तर्हि एतदेव वक्तुं शक्यते विवक्षितस्य अर्थस्य प्रकारान्तरेण प्रतिपादनम् अवगमन व्यापारेण प्रतिपादनम् वर्तते। पर्यायोक्तम् यथा यं प्रेक्ष्य इत्यत्र मदमान कर्तृका निवास प्रीतिः या वर्तते तस्याः त्यागः वर्णितः वर्तते। ऐरावतस्य मुखे इंद्रस्य हृदये च अनेन वाच्यार्थेन व्यंजनया प्रकाश्यते यत ऐरावण शक्रौ मदमान मुक्तौ जातौ इति। तो पर्यायोक्तम बिना वाच्य वाचकत्वेन यद्वचः ध्वनिकारात् पूर्वं भट्टोद्भटादयः ये आसन् ते ध्वनितत्त्वस्य अंतर्भावम् अस्मिन्नेव पर्यायोक्तालंकारे कृतवन्तः। पर्यायोक्तालंकारः भट्टोद्भटादिभिः अपि स्वीकृतः वर्तते। तत्रैव ध्वनितत्त्वं प्रविष्टम् आसीत्। यद्यपि ध्वनिशब्देन व्यङ्ग्यार्थः भट्टोद्भटादिभिः न प्रतिपादितः, किंतु ध्वनि शब्देन आनंदवर्धनेन यदुच्यते तस्य अस्तित्वम् आसीत्। एतत् अन्यत् विचारणीयं भवति यत् पर्यायोक्तालंकारे व्यङ्ग्यस्य अप्राधान्यं भवति, वाच्य एव चमत्कारः भवति। यथा ऐरावण शक्रौ मदमान मुक्तौ जातौ इति व्यङ्ग्यार्थ ज्ञाने तथा चमत्कारः नास्ति। यथा यत्र वर्णितं कि मदस्य निवासे महती प्रीतिः आसीत्, मानस्य निवासे महती प्रीतिः आसीत्, एवं प्रकारेण यह वाच्यार्थः वर्तते सा प्रीति त्यक्ता। तो प्रीति त्याग रूपः यह वाच्यार्थः स चमत्कारी वर्तते। मदे त्यागस्य कर्मत्वेपि कर्तृत्वस्य विवक्षयापि अत्र चमत्कारः अस्ति। अतः पर्यायोक्तौ यत् व्यङ्ग्यं भवति तत् व्यङ्ग्यम् अचमत्कारित्वात् ध्वनि व्यपदेशस्य हेतु